श्रीपरमात्मने नमः। गुरुवायुपुराधीशं विष्णुं नारायणं हरिं वासुदेवं जगन्नाथं कृष्णं वन्दे जगद्गुरुं। हरिः ओम् श्रीगुरुभ्यो नमः। हरिः ओम्। శ్రీమన్నారాయణీయము దశమస్కంధ పరిచ్ఛేదము 75వ దశకము కంసవధ. ప్రాతః సంత్రస్తభోజక్షితిపతివచసా ప్రస్తుతే మల్లతూర్యే సంఘేరాజ్ఞాంచ మంచానభియయుషి గతే నందగోపేపి హర్మ్యం కంసే సౌధాధిరూఢే త్వమపి సహ బలః సానుగశ్చారువేషో రంగద్వారం గతో భూః కుపితకువలయా పీడనాగావలీఢం పాపిష్ఠాపేహి మార్గాద్రుతమితి వచసా నిష్ఠురక్రుద్ధబుద్ధేః అంబష్ఠస్య ప్రణోదాదధికజవజుషా హస్తినా గృహ్యమాణః केळीमुक्तोऽथ गोपी कुचकलशचिरस्पर्धिनं कुम्भमस्य व्याहत्यालीयथास्त्वं चरणभुवि पुनर्निर्गतो वल्गुहासी हस्तप्राप्योऽप्यगम्यो झटिति मुनिजनस्येव धावन् गजेन्द्रं क्रीडन्नापात्य भूमौ पुनरभिपततस्तस्य दन्तं सजीवं मूलादुन्मूल्य तन्मूलग महितमहामौक्तिकान्यात्ममित्रे प्रादास्त्वं हारमेभिर्ललितविरचितं राधिकायै दिशेति गृह्णानं दन्तमंसे युतमथ हलिनारङ्गमङ्गाविशन्तं त्वां मङ्गल्याङ्गभङ्गी रभसहृतमनोलोचना वीक्ष्य लोकाः हंहो धन्यो हि नन्दो नहि पशुपालाङ्गना नो यशोदा नो धन्ये क्षणास्मस्त्रिजगति वयमेवेति सर्वे शंसुः पूर्णं ब्रह्मैव साक्षान्निरवधि परमानन्दसान्द्रप्रकाशम् गोपेषु त्वं व्यलासीर्न खलु बहुजनैस्तावदा वेदितो भूः दृष्ट्वाथ त्वां तदेदं प्रथममुपगते पुण्यकाले जनौघाः पूर्णानन्दा विपापाः सरसमभिजगुस्त्वत्कृतानि स्मृतानि चाणूरो मल्लवीरस्तदनु नृपगिरा मुष्टिको मुष्टिशाली त्वां रामं चाभिपेदे झटझटिति मिथो मुष्टिपातातिरूक्षम् उत्पातापातनाकर्षणविविधरणान्यासतां तत्र चित्रम् मृत्योः प्रागेव मल्लप्रभुरगमदयं भूरिशो बन्धमोक्षान् हाधिः कष्टं कुमारौ सुललितवपुषौ मल्लवीरौ कठोरौ न द्रक्ष्यामो व्रजामस्त्वरितमिति जने भाषमाणे तदानीम् चाणूरं तं करोद्भ्रामणविगळदसुम्पोथयामासिथोर्व्यां पिष्टो भून्मुष्टिकोऽपि द्रुतमथ हलिना नष्टशिष्टैर्दधावे कंसः संवार्य तूर्यं खलमतिरविदन् कार्यमार्यान् पितॄंस्तान् आहन्तुं व्याप्तमूर्तेस्तव च समशिषद्दूरमुत्सारणाय रुष्टो दुष्टोक्तिभिस्त्वं गरुड इव गिरिं मञ्चन्नुदञ्चत् खड्गव्यावल्गदुःसङ्ग्रहमपि च हठात् प्राग्रहीरौग्रसेनिं सद्यो निष्पिष्टसन्धिं भुवि नरपतिमापात्य तस्योपरिष्टात् त्वय्यापात्येतदैव त्वदुपरि पतितानाकिनां पुष्पवृष्टिः किं ब्रूमस्तदानीं सततमपि भिया त्वद्गतात्मा स भेजे
सायुज्यं त्वद्वधोत्था परमपरमियं वासनाकालनेमेः तद्भ्रातॄनष्टपिष्ट्वा द्रुतमथ पितरौ सन्नमन्नुग्रसेनं कृत्वा राजानमुच्चैर्यदुकुलमखिलं मोदयन् कामदानैः भक्तानामुत्तमञ्चोद्धवममरगुरोराप्तनीतिं सखायं लब्ध्वा तुष्टो नगर्यां पवनपुरपतेरुन्धिमे सर्वरोगान्। श्रीहरये नमः।